श्रीगुरुभ्यो नमः। हरिः ओम्। अश्मा च मे मृत्तिका च मे, अश्मा च मे मृत्तिका च मे, अश्मा च मे मृत्तिका च मे, गिरयश्च मे पर्वताश्च मे, गिरयश्च मे पर्वताश्च मे, गिरयश्च मे पर्वताश्च मे, सिकताश्च मे वनस्पतयश्च मे, सिकताश्च मे वनस्पतयश्च मे, सिकताश्च मे वनस्पतयश्च मे, हिरण्यं च मे यश्च मे, हिरण्यं च मे यश्च मे, हिरण्यं च मे यश्च मे, सीसं च मे त्रपुश्च मे, सीसं च मे त्रपुश्च मे, सीसं च मे त्रपुश्च मे, श्यामं च मे लोहं च मे, श्यामं च मे लोहं च मे, श्यामं च मे लोहं च मे, अग्निश्च म आपश्च मे, अग्निश्च म आपश्च मे, अग्निश्च म आपश्च मे, विरुधश्च म ओषधयश्च मे, विरुधश्च मवोषधयश्च मे, विरुधश्च मवोषधयश्च मे, कृष्टपच्यं च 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 मे, ग्राम्याश्च मे पशव आरण्याश्च, ग्राम्याश्च मे पशव आरण्याश्च, ग्राम्याश्च मे पशव आरण्याश्च, यत्नेन कल्पन्तां वित्तं च मे, यज्ञेन कल्पन्तां वित्तं च मे, यज्ञेन कल्पन्तां वित्तं च मे, वित्तिश्च मे भूतं च मे, वित्तिश्च मे भूतं च मे, वित्तिश्च मे भूतं च मे, भूतिश्च मे वसु च मे, भूतिश्च मे वसु च मे, भूतिश्च मे वसु च मे, वसतिश्च मे कर्म च मे, वसतिश्च मे कर्म च मे, वसतिश्च मे कर्म च मे, शक्तिश्च मेऽर्थश्च मे, शक्तिश्च मेऽर्थश्च मे, शक्तिश्च मेऽर्थश्च मे, एमश्च म इतिश्च मे गतिश्च मे, हेमश्च म इतिश्च मे गतिश्च मे, हेमश्च म इतिश्च मे गतिश्च मे, अश्मा च मे मृत्तिका च मे, गिरयश्च मे पर्वताश्च मे, सिकताश्च मे वनस्पतयश्च मे, हिरण्यं च मे यश्च मे, सीसं च मे त्रपुश्च मे, श्यामं च मे लोहं च मेऽग्निश्च म आपश्च मे, विरुधश्च ओषधयश्च मे, कृष्टपच्यं च मे, कृष्टपच्यं च मे, ग्राम्याश्च मे पशव आरण्याश्च, यज्ञेन कल्पन्तां वित्तं च मे, वित्तिश्च मे भूतं च मे, भूतिश्च मे वसु च मे, वसतिश्च मे कर्म च मे, शक्तिश्च मे तश्च म एमश्च म इतिश्च मे गतिश्च मे।